सर्वकाराणाम् आज्ञा अध्ययनस्य वयमपि अवकाशः अस्ति अवकाशः नास्ति अवकाशः अस्ति अवकाशः नास्ति अवकाशः अस्ति अधिकारी रात्रौ विद्यालये ज्वालयामास। किमर्थं गुरु? तिरस्कृतायाः पञ्जाब्याः स्पर्शनेन विद्यालयः अशुद्धः। तत् स्मरणार्थमेव कालातीतो महानुभवः विचित्रावसाराणां निरालम्बानां जनानां मध्यात् किरुतकारिकमानेनमेव मे लक्ष्यम् इति निश्चितवान् महानुभावः। सः स्वप्नोऽपि पुष्पितः। अनन्यदृशाः समरपद्धतिः आविष्कृत्य पतितजनानां समुद्धारणं साधितवान्। एतादृशाः बहवः धन्यमानाः अपि आसन् किल? निश्चयेन। चट्टम्बि स्वामी, श्रीनारायण गुरुदेवः, अय्या वैकुण्ठस्वामी, चावरय्यच्चन्, मुहम्मद अब्दुल रहमान साहिब् इत्येवम् आदेशः। अध्ययने सर्वेषाम् अधिकारः। यतेषाम् आचार्याणां कठिनप्रयत्नेन अद्यतन कैरळि सुगठित सुशोभिता सुविकसिता सर्वथा स्मरामः तन्नाम अय्यङ्गारिः। अज्ञानान्तकारस्य विवेचनसमत्वयोः अस्पृश्यत्वादि समस्यानां विरामो अत्र अवतरात्। अस्माकं लघुनाटकं समाप्तं। धन्यवादः।